वाल्मीकीय रामायणं बालकाण्डं अथ एकविंशः सर्गः। तच्छ्रुत्वा वचनं तस्य स्नेहपर्याकुलाक्षरं समान्निहु कौसिको वाक्यं प्रत्युवाच महीपतिं पूर्वमर्थं प्रतिश्रुत्य प्रतिज्ञां हातुमिच्छसि राघवाणामयुक्तोऽयं कुलस्यास्य विपर्ययः यदीदं ते क्षमं राजन् गमिष्यामि यथागतं मिथ्या प्रतिज्ञः काकुत्स्थो सुखी भव सुहृद्वृतः तस्य रोषः परितस्य विश्वामित्रस्य धीमतः चचाल वसुधा कृत्स्ना देवानां च भयं महत् त्रस्तरूपं तु विज्ञाय जगत्सर्वं महान् ऋषिः नृप्रतिं सुब्रतो धीरो वसिष्ठो वाक्यमब्रवीत् इक्ष्वाकूणां कुले जातः साक्षाद्धर्म इवापरः धृतिमान् सुब्रतः श्रीमान् न धर्मं ज्ञातुमर्हसि त्रिषु लोकेषु विख्यातो धर्मात्मा इति राघवः स्वधर्मं प्रतिपद्यश्व नाधर्मं वोढुमर्हसि प्रतिश्रुत्य करिष्येति उक्तं वाक्यमकुर्वतः इष्टापूतो बधो भूयात् तस्माद् रामां विसर्जय कृतास्त्रमकृतास्त्रं वा नैनं सक्ष्यन्ति राक्षसः गुप्तं कुशीकपुत्रेण ज्वलनेनामृतं यथा एष विग्रहवान् धर्म एष वीर्यवताम्बरः एष विद्याधिको लोके तपसश्च परायणम् एषोऽस्त्रान् विविधान् वेत्ति त्रैलोक्ये सचराचरे नैनमन्यः पुमान् वेत्ति न च वेत्स्यन्ति केचन न देवा नर्सयः केचिन्नामरा न च राक्षसः गन्धर्वयक्षप्रवरः स किन्नरमहोरगः सर्वस्त्राणि कृशा स्वस्य पुत्रः परमधार्मिकः कौसिकाय पुरा दत्ता यदा राज्यं प्रशासति तेऽपि पुत्रः कृशस्वस्य प्रजापतिसुता सुतः नैकरूपा महावीर्या दीप्तिमन्तो जया वहः जया च सुप्रभा चैव दक्षकन्येषु मध्यमे तेषु तेस्त्राणि शास्त्राणि शतं परमभास्वरं पञ्चाशतं सुतान् लेभे जया लब्धवरावरान् बधाया शूरसैन्यानामप्रयेणानरूपिणः सुप्रभाजनयच्चापि पुत्रान् पञ्चाशतं पुनः संहारान्नाम दुर्धर्षान् दूरक्रामान् वलीयशः तानि चास्त्राणि वेत्येष यथावत् कुशिकात्मजः अपूर्वाणां च जनने सक्तो भूयश्च धर्मवित् तेनास्य मुनिमुख्यस्य धर्मज्ञस्य महात्मनः न किञ्चिदस्त्य विदितं भूतं भव्यं च राघव एवं वीर्यो महातेजा विश्वामित्रो महायशः न रामगमने राजन् संशयं गन्तुमर्हसि तेषां निग्रहणे सक्तः स्वयं च कुशिकात्मजः तव पुत्रहितार्थाय त्वामुपेत्याभिजाचते इति मुनिवचनात् प्रसन्नचित्तो रघुवृषभश्च मुमोद पार्थिवाग्रयः गमनमभिरुरोच राघवस्य प्रथितयशः कुशिकात्मजाय बुद्ध्या। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे एकविंशः सर्गः।